श्रीललिता सहस्रनामस्तोत्रम्। ॐ ऐं ह्रीं श्रीं ॐ श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपासाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेषु कोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूर मज्जद्ब्रह्माण्डमण्डला शम्भगासोगपुन्नाग सौगन्धिकलसत्कसा गुरुविन्दमणिश्रेणी कनत्कोडीरमण्डिता अष्टमी चन्द्रविभ्राज तलिकस्थलशोभिता मुखचन्द्रकलङ्काभ मृगनाभिविशेषका वदनस्मरमाङ्गल्य गृहतोरणचिल्लिका वक्त्रलक्ष्मीपरीवाह चलन्मीनाबलोचना नवशम्भगपुष्पाभ नासादण्डविराजिता दारागान्धितिरस्कारी नासाभरणभासुरा कदम्बमञ्जरीक्लृप्ता कर्णपूरमनोहरा ताडङ्गयुगलीपूत तपनोटुपमण्डला पद्मरागशिलादर्श परिपाविकपोलफू नवविद्रुमबिम्बश्री यज्ञारीरदनच्छदा शुद्धविद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीडिकामोद समाकर्षदिगन्धरा निजसल्लाभमाधुर्य विनिर्भर्सितकच्छबी मन्दस्मितप्रभापूर मज्जत्कामेशमानसा अनाकलितसादृश्य सुबुक्कश्रीविराजिता कामेशपत्तमाङ्गल्य सूत्रशोभितकन्धरा कनकाङ्गदकेयूर कमनीयभुजान्विता रत्नक्रैवेयचिन्ताग लोलमुक्ताफलान्विता कामेश्वरप्रेमरत्न मणिप्रदीपणस्तनी नाभ्यालवालरोमाली लताफलकुसत्वयी लक्ष्यरोम लताधार दासामुन्नेय मध्यमा स्तनभारदलन्मध्य पट्टपन्थवलित्रया अरुणारुणकौसुम्ब वस्त्रपार्श्वत्कडीतडी रत्नकिङ्गिनिकारम्य रसनाथामभूषिता कामेशज्ञातसौभाग्य मार्दवोरुद्वयान्विता माणिक्यमुकुटाकार जानुद्वयविराजिता इन्द्रकोपपरिक्षिप्त स्मरधूनाभजङ्गिका कूढकुल्फा कूर्मपृष्ठ जयिष्णुप्रपदान्विता नगतीतिथि सञ्जन्न नमज्जनतमोगुणा पदद्वयप्रभाजाल पराकृतसरोरुहा सिञ्जानमणिमञ्जीर मण्डितश्रीपदाम्बुजा मराळिमन्दगमना महालावण्यसेवती सर्वारुणानवत्याङ्गी सर्पाभरणभूषिता शिवकामेश्वराङ्गस्था शिवा स्वाधीनवल्लभा।